पुष्पसम्भवे पुष्पस्य वकिमे च हुं फट् स्वाहा। वामे कुरुकोण दक्षिणे गणेशाय ऊर्ध्वे ब्रह्माय अनन्त लंबोदरं गजाननं विघ्ननाशनं नमो भगवद्गीताय श्रीकृष्णाय गोविन्दाय नमो नमः। ध्याय नित्यं महेश्वरजगद्गिरिवंशारितनवतंश्चैव रत्नागुणपतनिखिलं नमः शिवाय नमः। आवाहनं न जानाति पूजने पूजनं विसर्जनं हंस जय दुर्गाय नमः। कालाभ्यां पराकरिकुलभाजां मौलवन्देन्दुरेखां साङ्कर्यसिद्धिकां जय दुर्गाय नमः। सर्वमंगलमंगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते। सृष्टि स्थिति विनाशनं शक्तिभूते सनातने गुणाश्रय गुणमयि नारायणी नमोस्तुते। शरणागत दीनार्थ परित्राणपरायणि सर्वशक्ति हरिते नारायण। जयन्ती मंगला काली भद्रकाली कपालिनी दुर्गा शिवा कमाधात्री सहस्रधा नमोस्तुते। पाशक्रमालिकं भोज श्रीनिवाज्यं सौमय पद्माभ्याचन्द्रमात्रं गौरवर्णरुक्मं वरदां दुःखेन्दुलक्ष्मीदेव्यै नमः। लक्ष्मीस्तंनायरूपासि पाणिनान्तान्दायिनी हिनसन्तु श्रीभूत्ता गृहे कामपदा भव। विश्वरूपष्टभर्जासि पद्ये पद्मालयासु सर्वतो पाहि मां देवी मा लक्ष्मी नमोऽस्तुते। लक्ष्मीस्तं सर्वभूतानां वरदासि हरिप्रिये जागति तत्प्रपन्नं स्वामी भातुदर्शनं सिंह नमः। पुष्पं मनोहर सुगन्धिं देवधिदमन्तमार्गसिंह लक्ष्मी गणेशाय नमः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणत क्लेशनाशाय गोविन्दाय नमो नमः। तप्तकाञ्चन गौराङ्गी राधा वृन्दावनेश्वरी विषभानुसुतं देवी तं नमामि हरिप्रिये। हे कृष्ण करुणा सिन्धु दीनबन्धु जगत्पते गोपेश गोपिकाकान्त राधाकान्त नमस्तुते। वास्तुस्थित राधा कृष्ण गौर गोपाल पंचतत्त्व सहित सर्वेभ्यो देवी गणेभ्यो नमः। सर्व वास्तुमया देवा सर्ववृत्तिदर्श विज्ञेय वास्तुदेव नमस्तुते। लक्ष्मीस्तं ध्यानरूपासि पाणिनां प्रणदायिनि हिनसन्तु श्रीभूत्ता गृहे कामपदा भव। एतत् फलमूलं मिष्टान्नं नैवेद्यं सर्वेभ्यो देवी गणेभ्यो বাতাসা দেওয়া হলো না, একটা বাতাসা দিতে। বনস্পতি রসো দিব্য গন্ধাঢ্য সুমন হর ময়া নিবেদিতাং ভক্তা ধূপহং প্রতিগৃহ্যতাং ধূপদীপং সর্বেভ্যো দেবদেবী নমঃ। বিশ্বপুষ্প ভার্যাসি পদ্মে পদ্মাভ্যাস সর্বত্র। কিছু হয়নি, কিছু না, যা করছি একটু অন্য মনস্ক হয়ে গেছি। আসতে ওটাই তো।